सर्वाश्च यातु धान्यः असौ यस्ताम्रौ अरुण उत बभ्रुः सुमङ्गलः ये चेबागुं रुद्रा अभितो दिक्षु श्रिताः सहस्रसो वै शागुं हेडयीमहे। स्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीढुष्टभाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च जयोश्च मनुराजये पिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुत मानो अर्भगं मानभुक्षन्तमुत मान उक्षितं मानो वधीः पितरं मोत यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयवामृतात् यो रुद्रो अग्नो यो अप्सुजवोषधीषु यो रुद्रो नमः। श्रीकण्ठाय नमः। भक्तवत्सलाय नमः। भवाय नमः। शर्वाय नमः। त्रिलोकेशाय नमः। शितिकण्ठाय नमः। शिवाप्रियाय नमः। उग्राय नमः। कपालिने नमः। कामारये नमः। अन्धकासुरसूदनाय नमः। गङ्गाधराय नमः। ललाटाक्षाय नमः। कालकालाय नमः। कृपानिधये नमः। भीमाय नमः। परशुहस्ताय नमः। मृगपाणये नमः। जटाधराय नमः। कैलासवासिने नमः। कवचिने नमः। कठोराय नमः। त्रिपुरान्तकाय नमः। वृषाङ्काय नमः। वृषभारूढाय नमः। भस्मोद्धूलितविग्रहाय नमः। सामप्रियाय नमः। सर्वमयाय नमः। त्रयीमूर्तये नमः। अनीश्वराय नमः। सर्वज्ञाय नमः। परमात्मने नमः। सोमसूर्याग्निलोचनाय नमः। हविषे नमः। यज्ञमयाय नमः। सोमाय नमः। पञ्चवक्त्राय नमः। सदाशिवाय नमः। विश्वेश्वराय नमः। वीरभद्राय नमः। गणनाथाय नमः। प्रजापतये नमः। हिरण्यरेतसे नमः। दुर्दर्शाय नमः। गिरिशाय नमः। गिरीशाय नमः। अनघाय नमः। भुजङ्गभूषणाय नमः। भर्गाय नमः। गिरिधन्वने नमः। गिरिप्रियाय नमः। कृत्तिवाससे नमः। पुरारातये नमः। भगवते नमः। प्रमदाधिपाय नमः। मृत्युञ्जयाय नमः। सूक्ष्मतरवे नमः। जगद्व्यापिने नमः। जगद्गुरवे नमः। व्योमकेशाय नमः। महासेनजनकाय नमः। चारुविक्रमाय नमः। रुद्राय नमः। भूतपतये नमः। स्थाणवे नमः। अहिर्बुद्ध्याय नमः। दिगम्बराय नमः। अष्टमूर्तये नमः। अनेकात्मने नमः। सात्विकाय नमः। शुद्धविग्रहाय नमः। शाश्वताय नमः। खण्डपरशवे नमः। अजाय नमः। पाशविमोचकाय नमः। मृडाय नमः। पशुपतये नमः। देवाय नमः। महादेवाय नमः। अव्ययाय नमः। हरये नमः। भगनेत्रविधे नमः। अव्यक्ताय नमः। दक्षाध्वरहराय नमः। हराय नमः। परमेश्वराय नमः। श्रीसाम्ब सदाशिवाय नमः। नानाविधपरिमళपत्रपुष्प अष्टोत्तरशतनामपूजां समर्पयामि।